वर्तते इति प्रसिद्धिः संगीतशास्त्रे वर्तते। तेषामेव मुत्तस्वामिदीक्षितानां कृतिः अत्र गीयते। आनन्दामृतकर्षिणि अमृतवर्षिणि हरादिपूजिते शिवे भवानि आनन्दामृतकर्षिणि श्रीनन्दनादिसंरक्षिणि श्रीगुरुगुहजननि चिद्रूपिणि आनन्दहृदयनिलये सदये सद्यः सुवृष्टिहेतवे सन्ततं सद्यः सुवृष्टिहेतवे त्वां सन्ततं चिन्तये अमृतेश्वरि सलिलं वर्षय वर्षय वर्षय। मेघाः उपरि आकाशे वर्षं जनयामो वा न वा इति सन्देहेन वर्तन्ते इति कारणतः सन्देहस्य निवारणार्थम् अयं रागः गीयते। अर्थात् सन्देहस्य निवारणमित्युक्ते वर्षाभावः वर्षाभावं जनयति मेघः इति न मेघः वर्षं जनयति इति कारणतः जनयति इति मनसि भावनां कृत्वा अयं रागः गीयते। Mm-hmm.
Amrutavarshini
Gaza,